बद्रीग्राम समुद्भूतं द्वारकामायि वासिनं भक्ताभीष्ट प्रदं देवं साईनाथं नमाम्यहं। महोन्नत कुले जातं क्षीराम्बुधि समे शुभे द्विजराजं तमोग्नन्तं साईनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं साईनाथं नमाम्यहम्। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात् निर्मलं मम गात्रं च साईनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति साईनाथं नमाम्यहम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धापहर्तारं साईनाथं नमाम्यहम्। धनाढ्यां च दरिद्राण्यः समदृष्टेव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम्। समाधिष्ठोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्यमहिमानन्तं साईनाथं नमाम्यहम्। बद्रीग्राम समुद्भूतं द्वारकामायि वासिनं भक्ताभीष्ट प्रदं देवं साईनाथं नमाम्यहम्। महोन्नत कुले जातं क्षीराम्बुधि समे शुभे द्विजराजं तमोग्नन्तं साईनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं साईनाथं नमाम्यहम्। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात् निर्मलं मम गात्रं च साईनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति साईनाथं नमाम्यहम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धापहर्तारं
साईनाथं नमाम्यहम्। धनाढ्यां च दरिद्राण्यः समदृष्टेव पश्यति, करुणासागरं देवं साईनाथं नमाम्यहम्। समाधिष्ठोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्यमहिमानन्तं साईनाथं नमाम्यहम्। पत्रिग्राम समुद्भूतं द्वारकामायि वासिनं भक्ताभीष्टप्रदं देवं साईनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विजराजं तमोग्नन्तं साईनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं साईनाथं नमाम्यहम्। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात्, निर्मलं मम गात्रं च साईनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः, सर्वे पापाः प्रणश्यन्ति साईनाथं नमाम्यहम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः, भवबन्धापहर्तारं साईनाथं नमाम्यहम्। धनाढ्यां च दरिद्राण्यः समदृष्टेव पश्यति, करुणासागरं देवं साईनाथं नमाम्यहम्। समाधिष्ठोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्यमहिमानन्तं साईनाथं नमाम्यहम्। पत्रिग्राम समुद्भूतं द्वारकामायि वासिनं भक्ताभीष्टप्रदं देवं साईनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विजराजं तमोग्नन्तं साईनाथं नमाम्यहम्। जगदुद्धारणार्थं यो
नररूपधरो विभुः योगिनं च महात्मानं साईनाथं नमाम्यहम्। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात् निर्मलं मम गात्रं च साईनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति साईनाथं नमाम्यहम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धापहर्तारं साईनाथं नमाम्यहम्। धनाढ्यां च दरिद्राण्यः समदृष्टेव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम्। समाधिष्ठोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्यमहिमानन्तं साईनाथं नमाम्यहम्। पत्रिग्रामसमुद्भूतं द्वारकामायिवासिनं भक्ताभीष्टप्रदं देवं साईनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विजराजं तमोघ्नन्तं साईनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं साईनाथं नमाम्यहम्। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात् निर्मलं मम गात्रं च साईनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति साईनाथं नमाम्यहम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धापहर्तारं साईनाथं नमाम्यहम्। धनाढ्यां च दरिद्राण्यः समदृष्टेव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम्। समाधिष्ठोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्यमहिमानन्तं साईनाथं
नमाम्यहम्। पत्रिग्राम समुद्भूतं द्वारकामायिवासिनं भक्ताभीष्टप्रदं देवं साईनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विजराजं तमोग्नन्तं साईनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनञ्च महात्मानं साईनाथं नमाम्यहम्। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात् निर्मलं मम गात्रं च साईनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति साईनाथं नमाम्यहम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धापहर्तारं साईनाथं नमाम्यहम्। धनाढ्यां च दरिद्राण्यः समदृष्टेव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम्। समाधिष्ठोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्यमहिमानन्तं साईनाथं नमाम्यहम्। पत्रिग्राम समुद्भूतं द्वारकामायिवासिनं भक्ताभीष्टप्रदं देवं साईनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विजराजं तमोग्नन्तं साईनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनञ्च महात्मानं साईनाथं नमाम्यहम्। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात् निर्मलं मम गात्रं च साईनाथं नमाम्यहम्। यस्य दर्शनमात्रेण
नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति साईनाथं नमाम्यहम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धापहर्तारं साईनाथं नमाम्यहम्। धनाढ्यां च दरिद्राण्यः समदृष्टेव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम्। समाधिष्ठोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्यमहिमानन्तं साईनाथं नमाम्यहम्। पत्रिग्रामसमुद्भूतं द्वारकामायिवासिनं भक्ताभीष्टप्रदं देवं साईनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विजराजं तमोघ्नन्तं साईनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं साईनाथं नमाम्यहम्। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात् निर्मलं मम गात्रं च साईनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति साईनाथं नमाम्यहम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धापहर्तारं साईनाथं नमाम्यहम्। धनाढ्यां च दरिद्राण्यः समदृष्टेव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम्। समाधिष्ठोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्यमहिमानन्तं साईनाथं नमाम्यहम्। पत्रिग्रामसमुद्भूतं द्वारकामायिवासिनं भक्ताभीष्टप्रदं देवं
साईनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विजराजं तमोग्नन्तं साईनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं साईनाथं नमाम्यहम्। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात् निर्मलं मम गात्रं च साईनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति साईनाथं नमाम्यहम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धापहर्तारं साईनाथं नमाम्यहम्। धनाढ्यां च दरिद्राण्यः समदृष्टेव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम्। समाधिष्ठोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्यमहिमानन्तं साईनाथं नमाम्यहम्। पत्रिग्रामसमुद्भूतं द्वारकामायिवासिनं भक्ताभीष्टप्रदं देवं साईनाथं नमाम्यहम्। महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विजराजं तमोग्नन्तं साईनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं साईनाथं नमाम्यहम्। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात् निर्मलं मम गात्रं च साईनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति साईनाथं नमाम्यहम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धापहर्तारं साईनाथं नमाम्यहम्। धनाढ्यां च दरिद्राण्यः समदृष्टेव पश्यति
करुणासागरं देवं साईनाथं नमाम्यहम्। समाधिष्टोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्यमहिमानन्तं साईनाथं नमाम्यहम्।